श्री महालक्ष्मी महामन्त्रम् ॐ ह्रीं श्रीं लक्ष्मी महालक्ष्मी महा सर्वकामप्रदे सर्वसौभाग्यदायिनी अभिमतं प्रयच्छ सर्वगते सुरूपे सर्वदुर्जय ह्रीं सः नमः ॐ ह्रीं श्रीं लक्ष्मी महालक्ष्मी सर्वकामप्रदे सर्वसौभाग्यदायिनी अभिमतं प्रयच्छ सर्वगते सुरूपे सर्वदुर्जय ह्रीं सः नमः ॐ ह्रीं श्रीं लक्ष्मी महालक्ष्मी सर्वकामप्रदे सर्वसौभाग्यधायिनी अभिमतं प्रयच्छ सर्वगते स्वरूपे सर्वदुर्जये विमोचनी ह्रीम सह नमः